भगवत गीता का छठा अध्याय आत्म संयम योग। श्री भगवान वाच अनाश्रित कर्म फलम अनाश्रित कर्म फलम कार्य कर्म करोति यः स सन्यासी च योगी च न निरग्नि च क्रियं यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव। न यशन्यसङ्कल्पो योगी भवति कश्चन आरुरुक्षोमुने योगं कर्म कारणमुच्यते योगारूढस्य तस्य कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढ तदोच्यते। उद्धरिदात्मनात्मानं नात्मनमवसादयेत् आत्मैव्यात्मनो बन्धुरात्मैरिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जित अनात्मन तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहित शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनं शुहन्मित्रायुदासीनं मद्यतद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धि विशिष्यते। योगे युज्यित सततमात्मानं रहसि स्थितम् एकाकी यदचितात्मा निराशीरपरिग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनं नात्युचितं नातिनीचं चैलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यतचितेन्द्रियक्रियम् उपविश्यासने युज्या योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयचलं स्थिर सम्प्रेक्ष्य नासिकाग्रं स्वं दिशस्वानवलोकयन् प्रशान्तात्मा विगतविभ्रमचारिव्रते स्थित मनसंयम्यमच्चित्तो युक्त आसीत् मत्परः। युञ्जनेवं सदात्मानं योगी नियतमानस शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यस्तनतस्तु योगोऽस्ति न चैकान्तमनस्नतं न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नैङ्गतेषोपपास्मुता योगिनो यतचित्तस्य युज्यतो योगमात्मनं यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यत्तात्मनि तुष्यति सुखमात्यन्तिकं यतत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितः चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते
तं विद्यादुगसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निविर्णचेतसां सङ्कल्पप्रभवान् काम त्यक्त्वा सर्वान् शेषत मनसेवेन्द्रियग्रामं विनियम्यं समन्तत शनैरुपरं वेदबुद्ध्याधुरीगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलं स्थिरं ततो नियम्येत् दात्मनेव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषं सुखेन ब्रह्मसंस्पर्श मत्यन्तं सौखं स्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनम् यो मां पश्यन्ति सर्वत्र सर्वच मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतचितं यो मां भजत्येकत्वमाथितं सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यन्ति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुनवाच योऽयं योगस्वया प्रोक्तः साम्येन मधुसूदनम् एतस्याहं न पश्यामि चञ्चलत्वातिथिं स्थिराम् चञ्चलं हि मनः कृष्णं प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनोदुनिग्रहं चलम् अभ्यासेन कौन्तेय वैराग्येण च गुह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायत अर्जुनवाच अयदि हि श्रद्धयोपेत योगाचलितमानस अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कश्चिन्नो भयविभ्रष्ट छिन्नाभ्रमविव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपथि एतन्मे संशयं कृष्णं छेतुमर्हस्य शेषत त्वदन्यसंशयस्यास्य चेता न युपपद्यते श्री भगवानुवाच पार्थनैवेनामुत्रं विनाशतस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान्नुषित्वा शाश्वती शमां शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्विदुर्लभतरं लोके जन्म यद्विद्वशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धो कुरु नन्दनम्
पूर्वाभ्यासेन तेनेव हीयते यवशोऽपीशम् जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशोधकिल्बिष अनेकजन्म संसिद्ध ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिक कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मदगतेनान्तरात्मना श्रद्धावान् भजते यो मां तमे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयम योग नाम षष्ठोऽध्याय सम्पूर्णम्। ओम श्रीकृष्णार्पणमस्तु।